गुरुपूजनाचे मंत्र मन्त्र नमोस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः विष्णुब्रह्मेन्द्रदेवरजतनिगिरितटात् प्रार्थितो योऽवतिर्य शाक्याद्युद्दामकण्ठीरवनखरकरा घातसञ्जातमूर्च्छा छन्दो धेनुं यतीन्द्रप्रकृतिमगमयत् सुक्तिपीयूषवर्षेः सोऽयं श्रीशङ्करार्यो भवदवदहनात् पातु लोकानजस्रं कल्पशाखीयतीनां विगतधनसुताद् ईशनानां सदा नः पायाच्छोपद्यपादादिममुनिसहितश्रीमदाचार्यवर्यः ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्षम् एकं नित्यं विमलमचलं सर्वधीसाक्षिभूतं भावातीतं त्रिगुणरहितम् सद्गुरुं तन्नमामि नारायणं पद्मभवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यं श्रीशङ्कराचार्यमथास्य पद्म पादञ्च हस्तामलकं च शिष्यं तं तोटकं वार्तिककारमन्या न स्मद्गुरुं सन्ततमानतोऽस्मि विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिरिवो भूतं यथा निद्रया यः साक्षात्कुरुते प्रबोधसमये स्वात्मानमेवाद्वयं तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये अखण्डमण्डलाकारं व्याप्तं येन चराचरम् तत्पदं दर्शितं एन तस्मै श्रीगुरवे नमः गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः श्रुतिस्मृतिपुराणानां मालयं करुणालयम् नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः ॐ यज्ञेन यज्ञमयजन्तदेवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः यत्र पूर्वे साध्यास्सन्ति देवाः ॐ राजाधिराजाय प्रसह्यसाहिने नमो वयं वैश्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वैश्रवणो दधातु कुबेराय वैश्रवणाय महाराजाय नमः विश्वतश्चक्षुरुत विश्वतोमुखो विश्वतो, विश्वतो विश्वतस्पात् संबाहुभ्यां धमति सम्पत्त्रैर्द्यावा भूमिजनयन् देवैकः नाना सुगन्धपुष्पाणि यथा कालोद्भवानि च भक्त्या दत्तानि पूजार्थम् गृहान् परमेश्वर इति मन्त्रपुष्पाञ्जलिं समर्पयामि पुण्डलिका वरदाहरिविठलश्रीज्ञानदेवतुकारां पण्ढरिनाथ भगवान् की जय माौली ज्ञानेश्वरमहाराज की जय